नतोऽहं तुषारमिन्द्रं शकामगौरीश गम्भीरः मनोभूतं कोटिप्रभाश्री शरीरम् ऐस्फूरं मौलिः कलालीलीलं चारुगुङ्गाः लश्यन्दा बालेन्द्रं कंठी भुजङ्गाः चलतकुण्डलं भो सूर्येत्रं विशालं प्रसन्नानां नीलकण्ठं दयालं प्रकाशं संवाचर्माम्बरं मूण्डमालायं प्रियशङ्करं सर्वनाथं भजामि प्रचण्डप्रकटं प्रकलं पश्यम् अखण्डजं भानुकोटिप्रकाशनं त्रिशूलं निर्मलं शूलपाणिः भजेऽहं भवामि पतिवाङ्मस्यं कलातीतं कल्याणं कृपालकान्तिकारी सज्जना साधदातां पुरारिः चिदानन्द सन्तोः महोत्कारिः प्रसिद्धः प्रभु मन्त्रदाकारिः न वायतमुमानाथं पादारविन्दं भजितं लोके परिपाना नरानामः न तावतः सुखं शान्ति संतापनाशनं प्रसिद्धः प्रभु सर्वभूताशीषणं न जाना